कृतोस्तु नप्तापुजन्मकर्मटः प्राचीन वर्ष्यर्युवतो शतद्रुतो प्रचेतसो नाम सुचेतससुतान् अजेयनत्वत्करुणाङ्कुरानिव पितृशुश्रूषा निरतस्य शासनात् भवत्तपस्या विरता दशापि ते पयोनिधिं पश्चिममेत्य तत्तटे सरोवरं सन्दर्शुर्मनोहरम् तदा भवत्तीर्थमिदं समागतः भवो भवत्सेवकदर्शनाद्भुतः प्रकाशमासाद्य पुरप्रचेतसाम् उपादिशद्भक्ततमस्तवस्तवम् स्तवं जपन्तस्तममी जलान्तरे भवन्तमासे भृतायुतं समाः भवत्सुखास्वादरसादमीश्रियान् बभूव कालो ध्रुवन्नशीघ्रता अपोभिरेषामतिमात्रवर्धिभिः सयज्ञहिंसा निरतोऽपि पावितः पिता पितेषां गृहयातनादप्रदर्शितात्मा बहुदात्मतां ययौ कृपाबलेनैव पुरप्रचेतसां प्रकाशमागापदगेन्द्रवाहनः विराजचक्रारिवरायुधांशुभिः भुजाविरष्टाविरुदञ्चितद्युतिः प्रचेतसां तावदयाचतामपि त्वमेव कारुण्यभरद्वरानदाः भवद्विचिन्तापि शिवाय देहिनां भवत्वसौ रुद्रौतिश्च कामदा अवाप्यकान्तां तनयां महीरुहां तया रमध्वं दशलक्षवत्सरीं सुतोऽस्तु दक्षो नहुतक्षणाच्च मां प्रयाश्चेतिन्यगदो मुदैवतान् ततश्च ते भूतलरोधिनस्तरोन् क्रुधा दहन्तो दुहिनेन वारिताः द्रुमश्च दत्तां तनयामवाप्यतां त्वलुक्तकालं सुखिनोभिरेमिरे अवाप्य दक्षं च सुतं कुतध्वराः प्रचेतसो नारदलब्धया धिया अवापुरानन्दपदं तथाविदः त्वमेष वातालयनाथ पाहि माम्।